श्रीमन् नारायणीयं 83வது தசகம் பௌண்ட்ரகவதம் மற்றும் த்விவிதன் வதம். ராமோऽथ கோகுலகதே பிரமதா பிரசக்தே ஹூதானுபேத யமுனாதமனே மதாந்தே ஸ்வைரம் समारमति सेवकवादमूढः दूतं न्ययुङ्क्त तव पौण्ड्रकवासुदेवः। नारायणोऽहमवतीर्ण इहास्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्य तानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायाम्। दूतेऽथ यातवति यादवसैनिकस्त्वं यातो ददर्शिथ वपुः किल पौण्ड्रकीयम्। तापेन वक्षसि कृताङ्कमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलम्। कालायसं निजसुदर्शनमस्यतोऽस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षं च कर्तिथ ममर्धिथ चास्य सेनां तन्मित्रकाशिपशिरोऽपि चकर्थकाश्याम्। जाड्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सह सायुज्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात्। काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि भानरणाधिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत्। तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे कमपि नो चलितो विभो त्वं पार्श्वस्थमासु विससर्जिथ कालचक्रम्। अभ्यापदत्यमिति धाम्नि भवन्महास्त्रे हा हा इति विधृतवती खलु घोरकृत्या। रोषात् सुदक्षिणमदक्षिणचेष्टितं तं पुप्लोषचक्रमपि काशीपुरीम् अधाक्षीत्। स खलु विविधो रक्षोघाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा खलतां गतः। नरकसचिवो देशक्लेशं सृजन्नगरान्तिके झटिति हलिना युध्यन् अद्धापपाथ तलाहतः। साम्भं कौरव्यपुत्री हरणनियमितं सान्त्वनार्थी कुरूणां यातस्तद्वाक्यरोषात् धृतकरिनगरो मोचयामास रामः। ते गात्याः पाण्डवेयैः इति यदुपृथनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे। पवनपुरपते तापशान्त्यै निषेवे। पवनपुरपते तापशान्त्यै निषेवे। श्री गुरुवायूरप्पा चरणौ शरणं। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः।